गजेन्द्रमोक्षस्तोत्रम्। श्रीगजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदम् यतश्चेदम् येनेदम् य इदम् स्वयम् योऽस्मात्परस्माच्च परः तम् प्रपद्ये स्वयम्भुवम्। यस्वात्मनीदम् निजमाययार्पितम् क्वचित् विभातम् क्व च तत्तिरोहितम् अविद्धदृक्साक्षुभयम् तदीक्षते स आत्ममूलोऽवतु माम् परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु पालेषु च सर्वहेतेषु तमस्तदासीत् गहनम् गभीरम् यस्तस्य पारेऽभिविराजते विभुः। न यस्य देवा ऋषयः पदम् विदुः जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु। दिदृक्षवो यस्य पदम् सुमङ्गलम् विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमव्रणम् वने भूतात्मभूताः सुहृदः समे गतिः। न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिराम् विदूराय मनसश्चेतसामपि। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। क्षेत्रज्ञाय नमस्तुभ्यम् सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय। गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयम् प्रकाशाय नमस्करोमि। मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय। स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदे परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यम् धर्मकामार्थविमुक्तिकामा
भजन्त इष्टाम् गतिमाप्नुवन्ति किम् त्वाशिषो रात्यपि देहमव्ययम् करोतु मेधभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतम् तच्चरितम् सुमङ्गलम् गायन्त आनन्दसमुद्रमग्नाः तमक्षरम् ब्रह्म परम् परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियम् सूक्ष्ममिवातिदूरम् अनन्तमाद्यम् परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्ग्व्या च कलया कृताः यथार्चिषोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्त्यसकृत्स्वरोचिषः तथा यतोऽयम् गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यम् न स्त्री न षण्ढो न पुमान्न जन्तुः नायम् गुणः कर्म न सन्न चासन् निषेधशेषो च यतादशेषः चिचीविषे नाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षम् सोऽहम् विश्वसृजम् विश्वम् अविश्वम् विश्ववेदसम् विश्वात्मानमजम् ब्रह्म प्रणतोऽस्मि परम् पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यम् प्रपश्यन्ति योगेशम् तम् नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्त्मने नायम् वेद स्वमात्मानम् यच्छक्त्याहम् धिया हतम् तम् दुरत्ययमाहात्म्यम् भगवन्तमितोऽस्म्यहम्